नमस्ते स्वायुधायानाथाय कृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मानुनक्तविश्रुतः पक्कకుండా నమ్మ కొద్దిగా अधोयशिस्तवारेऽस्मन्निधेयितं नमस्ते भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकात्मिकालाय कालाग्निरुद्रा नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्मः नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय ऋषिमते पथीनां पतये नमो नमो बभ्रशाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगदां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो अपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाञ्छाय वृक्षाणां पतये नमो नमो भवन्तये वारिवस्कृतायोषधीनां पतये वृक्षैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नविताय धावते पतये नमः नमस्तः मानाय व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये निषङ्गिन इत्युमते तस्कराणां पतये नमो नमो वञ्चिते परिवञ्चिते स्थायुनां पतये नमो नमो निचेरवे परिजनायारण्यानां नमस्कृताभिभ्यो जिघागुं तद्भ्योमुष्णतां पतये नमो नमो सुमद्भ्यो नक्तञ्जलभ्यः प्रकृन्तानां पतये नमो नमो उष्णीतिने कुलञ्चानां पतये नमो नमः ईशुमद्भ्यो धन्वाभिभ्यश्च वो नमो नमः धन्वानेभ्यः प्रजदधानेभ्यश्च वो नमो इच्छभ्यो विषयेभ्यश्च वो नमो नमो अस्यभ्यो विद्येभ्यश्च वो नमो नमः भेषयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमः स्वभावदिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विद्यन्तेभ्यश्च वो नमो नमः सुगुम्हतेभ्यश्च वो नमो नमो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमः सक्षभ्यो वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो धन्वकृभ्यश्च वो नमो नमः मृगेभ्यश्च वो नमो नमः स्वपदेभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिवाय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः सुषेणाय च चुरसाय च नमः शूराय च अभिन्दते च नमो वरुणे च वरुधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च नमो निषङ्गिने च श्रीमते च नमस्तीक्ष्णेशवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः स्मृत्याय नमः काट्याय च नीप्याय च नमः सोज्याय च रस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमः वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईधिर्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च वशपतये च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो क्षेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः तार्याय च लाद्याय च नमः शिष्याय च भेन्याय च नमः शिखत्याय च नमः हिरण्याय च प्रवथ्याय च नमः किकुञ्जिलाय च क्षयणाय च नमः कपर्दिने च वलस्तये च नमः गुरुह्याय च नमः सल्प्याय च गेह्याय च नमः काट्याय च कोरेष्ठाय च नमः निवेश्याय च नमः पाकुंसव्याय च रजस्याय च नमः शिष्याय च हरित्याय च नमो लोप्याय नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च वर्णयज्ञाय च नमः पौर्माणाय च विघ्नते च नमः क्षितते च हृदयेभ्यो नमः विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः निरहतेभ्यो वत्केभ्यः द्रापेन्धतस्तते दरिद्रनील्लोहिता येषां पुरुषाणाम् येषां पशूनां मा वेर्मा रोमो येषां किञ्चनां मत् याते रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नाम्रजीवसे इमाकुं रुद्राय तवसे कपर्दिने क्षयद्वीराय परभरामहे मतिं
यथा नश्यमसद्विपदे चतुष्पदे विष्णुं पुष्टं ग्रामे अस्मिन्ननातरं रुडानो रुद्रोदनो मयि स्पृशि क्षयद्वीराय नमसा विधेमते यच्छन्तयोऽस्ति पुनराये पिता तस्य मुतमानोक्षितं मानवधेः पितरं मोहतमातरं प्रिया मानस्तनुवो रुद्ररीर्षः मानस्तोकेतनये मान आयुषमानो गोषमानो अश्वे श्रीर्षः वीरान्मानो रुद्रभामितो वधीरः विष्णुन्तो नमसा विधेमते आरात्ते गोघ्नमुतपूर्वशग्ने क्षयद्वीरायतं नमस्मेते अस्तु रक्षातनोति च देव ब्रूह्यता जनः शर्म यच्छद्विवराः श्रुतङ्गतसतञ्जुवानं मृगान्न भीमुपहत्तनमुग्रं मृडाचरित्रे रुद्रस्तवानोऽन्यन्ते अस्मन्यो पन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणत्वपरिद्वेषस्य धर्मतिरघायोः अवस्थिरामघवध्यस्तनश्वमेढ्यस्तोकायतनयामुलया मेढष्टमशिवतमशिवो नः सुमना भव परमे वृक्षायुधन्निधाय कृत्तिं वसान आचरपिनाकं बिभ्रदागहि विकिरितविलोहितनमस्तेऽस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्युपन्तुताः सहस्राणि सहस्रशः बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषागुं सहस्रयोजने वधन्वानि जन्मसि अस्मिन् महत्यर्नवेऽन्तरिक्षे भवाधि नीलग्रीवाश्रितकण्ठाः शर्वाधः क्षमाचराः नीलग्रीवाश्रितकण्ठादिवगुं रुद्रावपश्रिताः ये वृक्षेषु स्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विजिघातकपर्दिनः ये अन्येषु विद्यन्ति पात्रेषु प्रदोजनान् ये पथां पथि रक्षयैलवृदायुव्युधः ये तीर्थानि प्रचरन्ति सुगावन्तो निषङ्गिणः ये एतावन्तश्च भूयागुंसश्चो रुद्राविदस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो मुडयन्त ते यन्ति स्नो यश्च नोद्वेश्च तं भोजं भेद्धामि उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रोऽग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु एते सहस्रमिदं पाशामृत्योर्मर्त्याय हन्तवे तान्यज्ञस्य मायया सर्वान् वयजामहे मृत्युवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ अग्ना विष्णु सजोषसे मा वर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे ज्येष्ठ्यं च माधिपत्यं च मे मन्यश्च मे भामश्च मे मश्च मे अम्भश्च मे जमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वरस्मा च मे त्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे धनं च मे वशश्च मे त्रिशश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च मर्धं च मर्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मदिश्च मे सुमतिश्च मे ऊर्च मे सूनृता च मे पयश्च मे रहश्च मे घृतं च मे मधु च मे शग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च महोद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे भुज मे प्रभुज मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे भूयवाश्च मे ह्नं च मे क्षुश्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मृतुराश्च मे वेणवश्च मे श्यामाकाश्च मे निवाराश्च मे गिरयश्च मे पर्वताश्च मे शिखताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च मापश्च मे वीरहश्च मोषधयश्च मे कुष्ठपच्यं च मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्तां वृक्ष मे साम च मे स्तोमश्च मे जुश्च मे दीक्षा च मे अहोरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेतां गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रियवे च मे द्वितीयौहि च मे पञ्चाविश्च मे पञ्चावे च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौहि च मे पशा च मे रसभश्च मे वेहश्च मे अनड्वाञ्च मे धेनुश्च मे
प्राणो यज्ञेन कल्पतां पानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां च मे तिस्रश्च मे पञ्चच मे सप्तच मे नवच मे एकादश च मे त्रयोदश च मे पञ्चदश मे सप्तदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुस्रश्च मे अष्टौच मे षोडशश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रसवश्चाभिधश्च मूर्धा च व्यष्टियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनत्यायस्तम्मा देवा अवन्तु शोभायै पितरो न मदन्तु ॐ तत्सं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातुभेषजं शन्नोऽस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा आत्यतिष्ठद्दशाङ्गुलं पुरुषे वेदकं सर्वं यद्भूतं यच्छहोयम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागस्य पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्बोधयित्पुरुषः पादोऽस्येहाभवात्मनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद् विराडदायत विराजोऽधिपूरुषः प्रजातोऽत्यरिच्यते।